मुख्यातिथिभ्यः अपि निवेदनं यत् समयः यदि भवति चेत् भवती अपि तत्र समागत्य अस्मान् प्रेरयन्तु इति। यतोहि श्वः किञ्चित् बृहत् कार्यक्रमः वर्तते, अतः मध्याह्ने 11:00 तत् कार्यक्रमः सः कार्यक्रमः भविष्यति। अस्मिन् कार्यक्रमे इदानीं समयः अभवत्। अस्माकं अस्य कार्यक्रमस्य सञ्चालकमहोदयाः समुपस्थिताः सन्ति। सादरं पुनः सर्वेषां स्वागतं वन्दे। अहं राधाकान्तमहोदयं निवेदयामि। वन्दे। धन्यवादः मित्रप्रवरः। दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तये स्वानुभूत्यैकमानाय नमः शान्ताय तेजसे। नमो गणेभ्यो गणपतिभ्यश्च नमः सभायै सभापतिभ्यः। अयि मान्यमान्याः सुरभारती समाराधन संसक्त स्वान्ताः तत्तच्छास्त्रेषु निष्णाताः भ्रातरः भगिन्यश्च सर्वादौ श्वः अस्माकं 270तमः गणतन्त्रदिवसो वर्तते। तदर्थं भवतां समेषां कृते अशेषाशेष धन्यवादान् वच्मि। यथा भवद्भिर्ज्ञायते एव यत् गणतन्त्रदिवसम् अभिलक्ष्य अस्माभिः संस्कृतयुवपरिषदा स्वरभारती समुपासकैः आयोज्यते काचन द्विदिवसीया राष्ट्रीय संस्कृत युव संगोष्ठी। अस्याः गोष्ठ्याः प्रथम सत्रेऽस्मिन् स्वागतं करोम्यहं राधाकान्तः भवतां समेषां। स्वागतं सुस्वागतं सुस्वागतम्। अस्य सत्रस्य विषयो वर्तते 270तमः गणतन्त्रदिवसः भारतीय संस्कृत युवानः। अस्माकं पुरतः सत्रस्यास्य अध्यक्षवर्याः प्रोफेसर अर्कनाथ चौधरी गुरुवर्याः, मुख्यातिथि महोदयाः डॉक्टर के वरलक्ष्मी महाशयाः, मार्गदर्शक आचार्याः प्रोफेसर वाई.एस. रमेश महोदयाः समुपस्थिताः सन्ति। अहम् आचार्याणां समेषाम् आज्ञां हृदि निधाय सत्रस्यास्य औपचारिकम् उद्घाटनम् उद्घोषयामि। कार्यारंभे मंगलम भवेत् इति अस्माकम् आचार्याणां वर्तते काचित् परंपरा। तस्य एव परंपरायाः अनुपालनं कृत्वा मंगलगीतं प्रस्तौतुम् आकारयामि। अस्माकम् अंतरिक्ष अग्रवाल महाशयं यस्वः अत्र आगत्य मंगलगीतं प्रस्तौतु इति। आयुष्मान् अंकित अग्रवाल महाशयः। नमो नमः सर्वेभ्यः। श्रूयते? आमां श्रूयते? आमाम्। अहं वन्दे मातरं गीतं मङ्गलाचरणरूपेण प्रस्तौमि। वन्दे मातरम् वन्दे मातरम् सुजलां सुफलां मलयज शीतलां शस्य श्यामलां मातरं वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनीं फुल्लकुसुमितद्रुमदलशोभिनीं सुहासिनीं सुमधुरभाषिणीं सुखदां वरदां मातरं वन्दे मातरम्। कोटि कोटि कंठ
कल कल निनाद करले कोटि कोटि भुजै धृत खर करवाले अबला किनो माँ ए तो बोले बहुबल धारिणी नमामि तारिणी रिपुदल वारिणी मातरम वंदे मातरम। तुम्ही विद्या तुम्ही धर्म तुम्ही हृदि तुम्ही मर्म त्वं हि प्राणा शरीरे बाहुते तुम्ही मा शक्ति हृदये तुम्ही मा भक्ति तुम्हारे प्रतिमा गढ़ी मंदिरे मंदिरे वंदे मातरम। त्वं हि दुर्गा दश प्रहरण धारिणी कमला कमल दल विहारिणी वाणी विद्यादायिनी नमामि त्वां नमामि कमलाम् अमलाम् अतुलाम् सुजलां सुफलां मातरं वन्दे मातरं। श्यामलां सरलां सुस्मितां भूषितां धरणीं भरणीं मातरं वन्दे मातरं वन्दे मातरम्। नमो नमः। नमो नमः। धन्यवादः अंतरिक्ष भवतां सुमधुर स्तुत्याः प्रस्तुत्या नितरां मोमुद्यते अस्माकं हृदयं। धन्यवादः अशेषाशेष। अद्य अस्माकं राष्ट्रीय मतदाता दिवस इति वर्तते, तदर्थं भवतां समेषां कृते राष्ट्रीय मतदातृ दिवसस्य हार्दं हार्दं शुभाशयः। अग्रे नृयज्ञोऽतिथि पूजनम् इत्यादि रूपेण भगवता मनुना यत् समादिष्टं तस्य एव अनुपालनं कृत्वा अहम् अस्माकं समागतानां तत्रस्यास्य अतिथि आचार्याणां स्वागतं कर्तुम् आकारयामि आयुष्मतीं लक्ष्मी भगिनीं, यत्रात्र आगत्य समागतानाम् आचार्याणां श्रोतॄणां समेषां स्वागतपुरस्सरं परिचयं कारयतु इति। आयुष्मती लक्ष्मी कंवर भगिनी। धन्यवादाः राधाकान्त महोदयाय। नुमः गीर्वाण भरत्युपासकान्। अतीव हर्षस्य वृत्तम् इदं यत् अद्य वयं 270तमं गणतन्त्र दिवसम् उपलक्ष्य सम्मिलिताः स्मः। समेषामपि आगतानां संस्कृतपुत्रपुत्रीणाम् अस्य कार्यक्रमस्य प्रथमे सत्रे हार्दं स्वागतमस्ति, अभिनन्दनमस्ति। अद्य महद् आह्लादकरः विषयः अस्ति यद् अस्माकं मध्ये अद्यतनीयायां सभायाम् अध्यक्षपदं, मुख्यातिथिपदं, मार्गदर्शकपदं च अलङ्कुर्वन्तः सन्ति दिवानिशं संस्कृतकार्यं विहितारः स्वनामधन्याः डॉक्टर अर्कनाथ चौधरी महाभागाः, डॉक्टर के वरलक्ष्मी महोदयाः, प्रोफेसर वाईएस रमेश महाभागाश्च। अध्यक्षत्वे विलसिताः सुशोभिताः अनुपम वैयाकरणाः, सुप्रसिद्ध नैयायिकाः, प्रथित यशस्काः, विविध विद्या विद्योतितन्तः करणाः, काव्यरस समन्विताः डॉक्टर अर्कनाथ चौधरी महाभागाः सम्प्रति केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरे निदेशक पदम् अलङ्कुर्वन्ति। यथा सूर्याभायाम् उपरि समेषामपि जीवानाम् अधिकारः, तथैव महाभागानां ज्ञानप्रकाशे स्नेहसरितायां च समग्र देशे स्थितानां
संस्कृतपरिसरेषु अध्यापनरतानां संस्कृतानुरागिणाम् अधिकारः। गुरुवराः सोमनाथपरिसरे कुलपतिपदं, नानापरिसरेषु च आचार्यपदं स्वज्ञानपुञ्जेन आलोकितवन्तः। तथा स्वनामधन्यानां छात्रवत्सलानां ज्ञानपुञ्जानां सभायाम् अस्यां हृद्गभीरात् सप्रणितिपुरस्सरं हार्दं स्वागतम् अभिनन्दनं च अस्ति। पुनः मुख्यातिथिरूपेण नः मध्ये व्यभूषिताः सन्ति ज्ञानविज्ञानपरम्परा शास्त्राणां संरक्षणाय प्रसाराय च कटिबद्धाः डॉक्टर के वरलक्ष्मी महोदयाः। एताः सम्प्रति संस्कृत अकादमी ओस्मानिया विश्वविद्यालये उपनिदेशिका पदम् आभूषयन्त्यः सन्ति। अहर्निशं संस्कृतसेवारतानां महोदयानां ज्ञानसरिता समग्र देशे आधुनिक आन्तर्जालिक माध्यमेन प्रवाहमाना अस्ति। आमुखपटले अपि महोदयानां पोस्ट मीम्स इत्यादयः चतुर्षु भाषासु संस्कृतं विस्तारयन्ति। संस्कृतसेविकाभिः महोदयाभिः लिखिताः सम्पादिताः बहवः ग्रन्थाः टीकाः च यथा दयानंद गैरवाणी, सूरिविजयः, गणकपाणिनीयं, सूक्तिमाला, गोदावरी गाथा, साहसे श्रीः, शिशुस्वान्तम् इत्यादयः संस्कृत जगति दैदीप्यमानाः संस्कृत छात्रान् अध्यापकान् च व्यालोकयन्ति। तासां प्रखर विदुषीणां संस्कृत मातुः वरदपुत्रीणाम् आराष्ट्रे सुविख्यातानां डॉक्टर के वरलक्ष्मी महोदयानां भूरिशः सप्रणति पुरस्सरं शुभागमनं स्वागतं चास्ति। क्रमे अस्मिन् सम्प्रति अहम् अभिनन्दनं करोमि एतासां कार्यक्रम श्रृंखलानां मेरुदण्डानाम् अस्माकम् आदर्शभूतानां संस्कृत युव संगोष्ठीनां प्राणनिधीनां प्रोफेसर वाईएस रमेश महाभागानां। गुरुवर्याः केन्द्रीय संस्कृत विश्वविद्यालय जयपुर परिसरे शिक्षाशास्त्र विभागे आचार्यत्वेन अहर्निशं संस्कृत सेवा निरताः विलसन्ति। गुरुवराणामपि कोटिशः सप्रणति पुरस्सरं स्वागतं व्याहरामः। पुनः संस्कृत युव पक्षतः एकतन्त्रेण सभायाम् अस्यां सर्वेषां भारतभक्तानां संस्कृतानुरागिणाम् आचार्यप्रवराणाम् आगतानां दृष्टॄणां श्रोतॄणाम् आन्तर्जालिक माध्यमेन संयुक्तानां भावी दर्शकानां संस्कृत युव संगोष्ठी सदस्यानां च मत्पक्षतः सुरभारती समुपासक पक्षतः संस्कृत यूनां पक्षतः च हार्दं हार्दं मंगलागमनं स्वागतं चास्ति। धन्यवादाः। धन्यवादः आयुष्वती लक्ष्मी। भवत्याः अपि अत्र हार्दं हार्दं स्वागतं वर्तते। अस्माकम् इयं शृङ्खला गत एकवर्षात् आरभ्यमाना वर्तते। अस्य संक्षिप्तरूपेण परिचयं किञ्चित् दातुमिहेयम्। अस्माकम् इयं शृङ्खला गतवर्षीय अगस्त मासस्य 4 दिनाङ्के प्रारब्धा। तस्मिन् समये वयं भारतीय प्रतिभा सौन्दर्यम् इति शीर्षकम् अधिकृत्य द्विसत्रीया संगोष्ठी अस्माभिः आयोजिता। अनन्तरं श्रीकृष्ण जन्माष्टमी इत्यस्मिन् अवसरे कृष्णं वन्दे जगद्गुरुम् इति शीर्षकम् अधिकृत्य, अनन्तरं तस्य अग्रे विविधतायाम् एकता स्वतन्त्रता दिवसे, अनन्तरं प्रथमपूज्यः गजाननः गणपति बप्पा मौर्य, तस्य अग्रे आचार्य देवो भवः इत्यादि रूपेण गतवर्षे वयं संगोष्ठीः आचरिताः अस्माभिः आचरिताः। अस्मिन् वर्षे मकरसङ्क्रमणकाले मकरसङ्क्रान्ति इत्यस्मिन् अवसरे अस्मिन् वर्षस्य प्रथमा संगोष्ठी अस्माभिः आयोजिता। तस्याः संगोष्ठ्याः प्रथमसत्रस्य शीर्षकमासीत् मकरसङ्क्रमणस्य पुण्यकालः। द्वितीयसत्रस्य शीर्षकं तावत् चिरञ्जीविनो युवानः इति आसीत्। एवं रूपेण दशेष्ठीं वयं सर्वेपि दशेष्ठीं परिसमाप्य अधुना एकादशीम् इष्टिं कर्तुम् अत्र वर्तमानाः स्मः। एतदस्माकम् एकादशमः कार्यक्रमः अस्ति। अस्मिन् कार्यक्रमे पुनः भवतां समेषां स्वागतं वर्तते। अग्रे मुख्यातिथिवर्या अस्माकं पुरतः उपस्थिता अस्ति।
सम्प्रति कालः अस्ति मुख्यातिथीनां सम्भाषणस्य। अहं निवेद्यते साक्षात् मातृकल्पां डॉक्टर के वरलक्ष्मी महाशयां। वस्तुतः अधुना स्यादेव कोऽपि संस्कृत प्रेमी संस्कृत युवा यह फेसबुक इंटरनेट चालयति और मातृकल्पां न जानाति। अहमपि मातृकल्पां साक्षात् तु मातृकल्पया सह मेलनं न जातं, किन्तु संस्कृत मीम्स इत्यादि रूपेण मातॄणाम् आशीर्वादः अस्माभिः प्राप्तः। संस्कृत मीम्स इत्यस्य समूहः अहं यद् निर्मितवान् तस्य आधारः तस्य प्रेरणापुञ्जः मातृकल्पा एव आसीत्। अतः अहं पुनः एकं वारं संस्कृत युवा पक्षतः, सुरभारती समुपासकानां पक्षतः, संस्कृत परिषद पक्षतः मातॄणां कृतज्ञतां प्रकटयामि। मया आचार्य निवेद्यते यत् स स्वीय अतिथि भाषणेन अस्मान् अभिसिञ्चतु इति। मातृकल्पा डॉक्टर के वरलक्ष्मी महाशया, स्वागतम्। ॐ यां मेधां देवगणाः पितरश्चोपासते तया मामद्य मेधयाग्ने मेधाविनं कुरु। नमः सर्वेभ्यः। सुरभारती समुपासकैः समायोज्यते द्विसत्रीय राष्ट्रीय संस्कृत युव संगोष्ठी। 270तमः गणतंत्र महोत्सवः आचर्यते। शीर्षिका अस्ति भारतीयाः संस्कृतयुवानः इति। कार्यक्रमस्य अध्यक्षेभ्यः जयपुर परिसरस्य राष्ट्रीय संस्कृत विश्वविद्यालयस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य निदेशकेभ्यः, विद्वद्वरेभ्यः, प्राचार्येभ्यः, अर्कनाद चौधरी महाभागेभ्यः नमांसि भूयांसि। प्राचार्येभ्यः वैएस रमेश महोदयेभ्यः, अन्येभ्यः प्राचार्येभ्यश्च नमस्सुमांजलिः। सुरभारती समुपासकेभ्यः, संस्कृत छात्रेभ्यः सर्वेभ्यः अभिनन्दनानि। 270तमं गणतंत्र महोत्सवम् अभिलक्ष्य वयं सर्वे आत्मानम् अभिनन्दामः। यतः अस्मिन् दिवसे राष्ट्रमिदं स्वतन्त्रमिति उद्घोषितं त्यागधनैः अस्मन्नायकैः। लोकतन्त्रीय संविधानमपि अस्मिन् दिवसे आचरणे समानीतम्। अहम् एकं पीपीटी प्रस्तुतिं निर्मितवती। तस्य माध्यमेन स्वव्याख्यानं प्रस्तोतुम् इच्छामि। तद् यदि पीपीटी सिद्धमस्ति तर्हि तत् प्रदर्शनपुरस्सरं मम व्याख्यानं भवतु इति आशासे। लोकतन्त्रीय संविधानं महद्भिः विद्वद्भिः निर्मितम्, अधुना च आचरणे आनीयते। तस्य फलं वयं सर्वे अनुभवामः। यदि पीपीटी सिद्धमस्ति तर्हि, अथवा अहं शेर् स्क्रीन् माध्यमेन कर्तुमिहे। किमुच्यते भवद्भिः? क्रियतां शेर् स्क्रीन् माध्यमेन करोमि। होस्ट डिसेबल्ड पार्टिसिपेंट स्क्रीन शेयरिंग तस्य यदि एबल करोति। क्षमतु महोदय। सावित्री महोदया अस्ति, भवती कृपया कृष्णकांत पंचार्यां होस्ट करोतु। सावित्री देवी नाम्ना यः अस्ति। सावित्री महोदया, भवती कृपया कृष्णकांत पंचार्यां करोतु होस्ट, अथवा मां करोतु। आं महोदय। आम्।
संविधानस्य कानिचन वाक्यानि अस्तु प्रस्तुतिः यदा प्रदर्श्यते तदा दर्शनं श्रवणम् उभयमपि भवति ततोपि पूर्वं श्रवणं वा भवतु संविधानस्य कानिचन वाक्यानि द पीपल ऑफ इंडिया having solemnly resolved to constitute India into a sovereign democratic republic and to secure to all its citizens justice, social, economic, and political, liberty of thought, expression, belief, faith, and worship, equality of status and of opportunity, and to promote among them all fraternity, assuring the dignity of the individual and the unity of the nation. In our Constituent Assembly, this 26th day of November 1949, do hereby adopt, enact, and give to ourselves this Constitution. यथा स्वतंत्रता संग्रामस्य योद्धृभिः अस्मन् नायकैः लोकतन्त्रीय संविधाने विचाराः प्रस्तुताः तथा अस्माकं मन्त्रद्रष्टृभिः ऋषिभिरपि वैदिकसूक्तेषु उदात्ताः विचाराः प्रकटिताः ये अस्मिन् दिवसे विशेषतया संस्मरणीयाः अस्माकं कर्तव्यं किमिति स्मर्तव्यम् मनुना उक्तं भूतं भव्यं भविष्यं च सर्वं वेदात् प्रसिद्ध्यति बिभर्ति सर्वभूतानि वेदशास्त्रं सनातनम् वेदस्य प्राशस्त्यं मनुः प्रावोचतीत्थं तत्र राष्ट्रं राष्ट्रीयता प्रजाः एतेषां सर्वेषां विचाराः वैदिकसूक्तेषु ऋषिभिः प्रस्तुताः राष्ट्रं राष्ट्रदुर्गबलानि च इति अमरकोशः तद् राष्ट्रीयः राष्ट्रे भवः इति राष्ट्रीयः अथवा राष्ट्रीयः इति कोशगतार्थः अधिवासी जनता प्रजाः इति मनुस्मृतिः राष्ट्रे यः निवसति सः इत्यर्थः राष्ट्रीयता राष्ट्रीयस्य अथवा राष्ट्रीयस्य यः भावः भवति स च राष्ट्रीयता अथवा राष्ट्रीयता इति अस्ति तो राष्ट्रीयता संबंध सामान्यार्थे प्रयुज्यते राष्ट्रीयता हितार्थे च प्रयुज्यते इति स्मर्तव्यम् तो हितार्थे संबंध सामान्यार्थे च राष्ट्रीयतायाः विचाराः ऋग्वेदस्य संवनन सूक्ते यजुर्वेदस्य ईशावास्य मंत्रेषु अथर्ववेदस्य पृथ्वी सूक्ते सामनस्य सूक्ते च प्रस्तुतः राष्ट्रं राष्ट्रस्य उत्थानं भवेत् तदर्थं नागरिकेषु के गुणाः अपेक्षिताः भवन्ति इति उक्तमित्थं सत्यं बृहद्रुतमुग्रं दीक्षा तपो ब्रह्म यज्ञः पृथिवीं धारयन्ति सानो भूतस्य भव्यस्य पत्न्युरुं लोकं पृथिवीं नः कृणोतु नागरिकेषु अस्मासु अस्माकं राष्ट्रस्य उत्थानार्थं सत्यं ऋतम् उग्रम् अथवा क्षात्रशक्तिः दीक्षा तपः ब्रह्म अथवा ज्ञानशक्तिः यज्ञश्च सप्त एते गुणाः भवेयुः इति वैदिक उक्तिः एतैः गुणैः एव राष्ट्रं धार्यते इति आर्योक्तिः अनन्तरं राष्ट्रं प्रजाः माता भूमिः अत्र राष्ट्रस्य प्रजानां मध्ये च कीदृशः सम्बन्धः एक उदात्तः सम्बन्धः कल्पितः माता भूमिः पुत्रोऽहं पृथिव्याः एषा तु बहु प्रसिद्धा सूक्तिः अस्ति राष्ट्रं मातृस्वरूपिणी नागरिकाः वयं पुत्रकल्पाः इति महोदय इदानीं भवती होस्ट अस्ति भवती कर्तुं शक्नोति करोमि पुनरेकवारम् अवकाशः दीयताम् अवकाशः वर्तते आचार्य भवती करोतु
मिनिमैस् कर्तुम् इच्छामि वस्तुतः। निमेषमेकम्। अधुना दृश्यते इति चिन्तयामि। आम् आचार्य। अधुना दृश्यते खलु? आम् आचार्य, आम्। हा। हा। संविधानस्य वचनानि एतानि मया पूर्वमेव प्रस्तुतानि। एतादृशविचाराः अस्माकं वैदिकसूक्तेषु अपि ऋषिभिः प्रस्तुताः। तत्र राष्ट्रं, राष्ट्रियता, प्रजाः इत्यादीनां विषये बहुधा विचाराः प्रकटिताः। राष्ट्रम् इत्युक्ते राष्ट्रदुर्गबलानि इति अमरकोशः, राष्ट्रियः इत्युक्ते राष्ट्रेभवः इति राष्ट्रियः अथवा राष्ट्रीयः इति कोशगतार्थः, अधिवासी जनता प्रजाः इति मनुस्मृतिः, राष्ट्रियः निवसति इति। तो राष्ट्रियता, राष्ट्रियस्य अथवा राष्ट्रियस्य यः भावः भवति स च राष्ट्रियता अथवा राष्ट्रीयता इति अस्ति। अनन्तरं राष्ट्रम्, अस्य उत्थानार्थं नागरिकेषु अस्मासु अपेक्षितः गुणाः के इति वेदमित्थं वदति। सत्यं, बृहत्, ऋतम्, उग्रं, दीक्षा, तपः, ब्रह्म, यज्ञः, पृथ्वीं धारयन्ति, एते गुणाः अस्मासु भवेयुः। तदेव राष्ट्रम् उत्थानपथं गच्छति, राष्ट्रस्य उत्थानं भवति इति। अनन्तरं राष्ट्रस्य प्रजानां मध्ये च कीदृशः सम्बन्धः? माता भूमिः इयं मातृस्वरूपिणी, वयं नागरिकाः पुत्रकल्पाः इति पृथ्वी सूक्तं वदति। माता भूमिः पुत्रोऽहं पृथिव्याः इति। त्वज्जाताः त्वयि चरन्ति मत्याः, त्वं बिभर्षि द्विपदश्चतुष्पदः, तव इमे पृथिवी पञ्चमानवाः, येभ्यः ज्योतिः अमृतं मर्तेभ्यः बुद्ध्यन् सूर्यः रश्मिभिः आतनोति इति। यत्र अनन्तरं राष्ट्रस्वरूपं वर्णयति अपरमेकं मन्त्रं। जनं बिभ्रति बहुधा विवाचसं, नानाधर्माणं पृथिवी यथौकसं, सहस्रं धारा द्रविणस्य मेदुहां, ध्रुवा इव धेनुः अनपस्फुरन्ति। राष्ट्रे, अस्माकं देशे नागरिकाः वयं भिन्नभाषाभाषिणः, नानासम्प्रदायानुसारिणः, भिन्नस्थाननिवासिनः। इयं पृथिवी धेनुः इव, यथा धेनुः अविचला सति क्षीरं ददाति, तदा एषः देशः अथवा इयं पृथिवी प्रजाभ्यः सम्पत्तिं प्रयच्छति इति, अथवा प्रयच्छतु इति अत्र स्तुतिः अस्ति। राष्ट्रस्य भौगोलिकस्वरूपं वर्णयति अपरः मन्त्रः। ये ग्रामाः यदरण्यं, याः सभाः अधिभूम्यां, ये सङ्ग्रामाः समितयः, तेषु चारु वदेमते इति। एवं राष्ट्रं भवति, अनन्तरं प्रजाः सन्ति, तर्हि प्रजानां पालनं कथं भवेत् इति वेदे तत्र काचित् संविधानस्य कल्पना अस्ति। तत्र सभाः भवन्ति इति। कति सभाः? तिस्रः सभाः इति। त्रीणि राजाना विदधे पुरूणि, परिविश्वानि भूषतः सदांसि अपश्यमत्र,
मनसा जगन्वान् व्रते गन्धर्वा अपि वायुकेशान् इति. सो राजार्यसभा राजकार्याणि निर्वहति, आर्यविद्यासभा विद्याप्रचारोन्नतिकार्ये निर्वहति, आर्यधर्मसभा धर्मोन्नतिः धर्म अधर्मक्षयश्च आर्यधर्मसभया क्रियते इति उल्लिखितम्. अत्र यजुर्वेदे अपरमेकं महत्त्वपूर्णं विषयं मन्त्रः एषः मन्त्रः प्रस्तौति. यत्र ब्रह्म च क्षत्रं च सम्यं चौचरतः सः तं लोकं पुण्यं यज्ञेशं यत्र देवाः सह अग्निना. अस्मिन् मन्त्रविशेषे ब्रह्म क्षत्रम् इति पदद्वयप्रयोगः अस्ति. ब्रह्म तन्नाम ज्ञानशक्तिः. ज्ञानशक्तेः केन्द्रं किं? विद्वांसः. तो विद्वांसः इति अर्थः ब्रह्म इति शब्दस्य अर्थः. क्षत्रं तत्तु क्षात्रशक्तिः, सेना. तो यस्मिन् राष्ट्रे ब्रह्मविदः विद्वांसः शौर्य धैर्य गुणान्विताः राजानः च मिलित्वा राजकार्याणि निर्वहन्ति तत्र धर्मः सुखं च विराजेते इति अस्य मन्त्रस्य अर्थः, गूढार्थः. तो क्षात्रशक्तिः अस्माकं सेना अस्ति, भारतीया सेना अहर्निशं देशं रक्षति. तर्हि ज्ञानशक्तिः तन्नाम विद्वांसः, विद्वत्तल्लजाः, विद्वत्कुलं. तत् किं करोति? देशसंस्कृतिं संरक्षति. कीदृशी संस्कृतिः? कीदृशी अस्माकं संस्कृतिः? प्रथमा संस्कृतिः इति वेदः उद्घोषयति. अच्छिन्नस्य ते देव सोम सुवीर्यस्य रायस्पोषस्य ददितारः स्याम सा प्रथमा संस्कृतिर्विश्ववारा स प्रथमो तरुणो मित्रोऽग्निः. अत्र संस्कृतिः विश्ववारा संस्कृतिः, प्रथमा संस्कृतिः इति ऋषिभिः उद्घोषितम्. एषा संस्कृतिः वैदिकी संस्कृतिः. तो वेदोक्तिः इत्थमस्ति चेत् लौकिक उक्तिरपि केनचित् विदुषा उक्ता अस्ति. वैदिकी संस्कृतिः इति या जाता तुहिनाचलस्य शिखरे तप्तात्मनां शान्तये या लक्ष्मी मदनाशिनी क्षितिभुजां या ब्रह्मतेजोमयी या प्रेम्णा वसुधातले सुरपुरादुत्कर्षमातन्वती त्रैलोक्ये महिमानमञ्चतु नवं सा संस्कृतिर्वैदिकी इति. अस्माकं वैदिकी संस्कृतिः कीदृशी इति संस्कृतज्ञाः एव प्रमाणं. ते संस्कृतं संस्कृतिं च सम्यक् जानन्ति इत्यतः एव संस्कृतक्षेत्रं प्रविष्टवन्तः. भारतीयाः संस्कृतयुवानः इति शीर्षिका अस्ति. एतयोः संस्कृत्योः परिरक्षणं कर्तव्यं. कैः? भारतीयैः संस्कृतयुवभिः युष्माभिः. कथं कर्तव्यं? नैषधीयचरिते उक्तम् अधीतिबोधाचरणप्रचारणैः इति. तथा अधीतिबोधाचरणप्रचारणैः भारतीयैः संस्कृतयुवभिः युष्माभिः सर्वैः संस्कृतसंस्कृत्योः परिरक्षणं कर्तव्यं. भवन्तः कुर्वन्ति एव. पुनः बोधनं केवलम् औपचारिकमेव. भवन्तः कुर्वन्ति, तस्य प्रमाणं लोके दृश्यते. यजुर्वेदे अपि उक्तं कुर्वन्नेवेह कर्माणि जिजीवे चेच्छमं समाः. ये कुर्वन्ति, निरतं कुर्वन्ति, संस्कृत्योः परिरक्षणं कुर्वन्ति, स्वकर्तव्यं निर्वहन्ति, ते जयं प्राप्नुवन्ति. अथर्ववेदेऽपि उल्लिखितं कृतं मे दक्षिणे हस्ते. यः पुरुषार्थं दक्षिणेन हस्तेन करोति तस्य किं भवति? जयः. सः जयं प्राप्नोति. कथम्? अनायासेन प्राप्नोति. सो वामेन हस्तेन जयं प्राप्नोति इति वेदे उक्तं.
कृतं मे दक्षिणे हस्ते जयो मे सव्य आहितः इति। यदि वयं पुरुषार्थः दक्षिणेन हस्तेन पुरुषार्थं कुर्मः तर्हि वामेन हस्तेन जयं प्राप्नुमः। किमिदं एतस्य प्रमाणं किं? वेदोक्तेः प्रमाणं किम्? अहम् आत्मनः वृत्तमेव प्रस्तौमि। दक्षिणेन हस्तेन अहं यथा कर्माणि करोमि तर्हि वामेन हस्तेन तन्नाम अनायासेन कथं जयं प्राप्नोमि इति। भवन्तोऽपि तत्र प्रमाणमेव यथा अस्माकं वैदिकैः ऋषिभिः प्रोक्तं तद्वत् अस्माकम् अधुनातनगुरवः तन्नाम अर्कनाथचौधरी भवतः सर्वान् अपि अर्कनाथचौधरी महाभागाः रमेश प्राचार्याः रमेश महोदयाः इतरे च आचार्याः मार्गनिर्देशनं कुर्वन्ति। तद्वत् मामपि नैके आचार्याः मार्गं निर्दिशन्ति। तत्र मूर्धन्याः सन्ति महामहोपाध्यायाः दोर्बल प्रभाकर शर्मा महोदयाः, पुल्लेल श्रीरामचन्द्रवर्याः, एते सर्वे ऋषिकल्पाः। दोर्बल प्रभाकर शर्मा महोदयानाम् उदाहरणमेव प्रस्तूय अहं कथं मां गुरवः अस्माकं गुरवः अस्मान् प्रेरयन्ति, संस्कृतसंस्कृत्योः परिरक्षणे प्रेरयन्ति इति प्रस्तौमि। भारतीयाः न केवलं भारतीयाः विदेशीयाः अपि दोर्बल प्रभाकर शर्मा महोदयान् जानन्ति एव। ते ऋषिकल्पाः, आन्ध्रप्रदेशे संस्कृतभारत्याः अध्यक्षाः, अष्टावधानिनः, अनन्तरं महान्तः विद्वांसः सन्तोपि सामान्यजनान् अपि संस्कृतं बोधयन्ति। तदर्थं संस्कृतशिबिराणि 10 दिनशिबिराणि चालयन्ति, शिक्षकप्रशिक्षकशिबिराणि चालयन्ति। अस्मान् छात्रानपि ते प्रेम्णा आहूय प्रेरयन्ति, संस्कृतप्रचारे नियोजयन्ति। तादृशाः रचनाकर्मणि अपि दोर्बल प्रभाकर शर्मणां मार्गदर्शनेनैव अहं रचनाकर्मणि प्रवृत्ता। मम रचनाः सर्वाः अपि ते प्रत्यक्षरं परिशील्य परिष्कृत्य सम्पाद्य आशिषा माम् अनुगृह्णन्ति। इतः पूर्वं मम परिचयवृत्ते भवन्तः यानि पुस्तकानि मदीयानि मदीय सम्पादितानि पुस्तकानि भवन्तः प्रकटितवन्तः, तेषु बहूनि पुस्तकानि दोर्बल प्रभाकर शर्मा महोदयैः एव सम्पादितानि। तेषाम् अनुग्रहेण तेषां मार्गदर्शनेन अहम् एतादृशम् उन्नतस्थानम् अलङ्करोमि। अधुना समाजे प्रतिष्ठा पदम् अलङ्करोमि। युवानः विशिष्य मां परिचिन्वन्ति। तस्य कारणं व्यङ्ग्यचित्राणाम् अनुवादः एव। अस्मिन् विषये अनुवादरचनाकर्मणि अहं दोर्बल प्रभाकर शर्मा महोदयात् प्राप्तवती, कौशलं प्राप्तवती चेत् व्यङ्ग्यचित्राणां विशिष्य व्यङ्ग्यचित्राणाम् अनुवादकर्मणि मां प्रचोदितवन्तः सन्ति फणिकुमारवर्याः, संस्कृताभिमानिनः, संस्कृतछात्राः, संस्कृतस्वाध्यायनिरताः, ये अस्मिन् कार्यक्रमे अपि उपस्थिताः। फणिकुमारवर्याः निवृत्ताः IAS अधिकारिणः, सततं लोकव्यवहारं परिशीलयन्ति, प्रचारोपायान् सर्वदा चिन्तयन्ति। व्यङ्ग्यचित्राणां संस्कृत अनुवादेन संस्कृतप्रचारः महता प्रमाणेन भवति, प्रभावोऽपि महान् प्रभावः अपि भवति इति सः विचिन्त्य मां प्रचोदितवान्। एतादृशानां ऋषिकल्पानां, विदुषाम्, अनन्तरं संस्कृताभिमानिनां मार्गदर्शनेन अहं यथा उन्नतस्थानं प्राप्तवती, अनन्तरम् अनपेक्षितमपि
अनपेक्षितां कीर्तिमपि प्राप्तवती। वस्तुतः अहं कीर्तिकाङ्क्षया एतद् अनुवादकार्यं वा किमपि कार्यं वा न करोमि, तथापि अनपेक्षिततया एतत् सर्वमपि सम्प्राप्तं। यथा कृतं मे दक्षिणे हस्ते जयो मे सव्य आहितः इति। तो गुरूणां मार्गदर्शनं कथम् अस्मान् उन्नतस्थानं प्रापयति इति एतदेकं प्रमाणं प्रस्तौमि। तथैव प्राचार्याणाम् अर्कनाथचौधरी महाभागानां YS रमेश महोदयानाम् इतरेषाम् आचार्याणां च मार्गदर्शने भारतीयाः संस्कृतयुवानः भवन्तोऽपि संस्कृतमातुः परिरक्षणे जीवनं सार्थकं कुर्वन्ति इति आशासे। मम व्याख्यानमिदं मह्यं 20 निमेषसमयः दत्तः। प्रायः सः समयः अवसितः इति भावयामि। मम एतद् व्याख्यानं यजुर्वेदस्थं वैदिकराष्ट्रगीतेन उपसंहरामि। ॐ आब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतां, राष्ट्रे राजन्यः शूरैशव्योऽधि व्याधि महारथो जायतां, दोग्ध्रिधेनुर्वोढानड्वानाशुः सप्तिः पुरन्धिर्योषा जिष्णुरथेष्टाः, सभेयो युवास्य यजमानस्य वीरो जायतां, निकामे निकामे नः पर्जन्यो वर्षतो, फलवत्यो नवोषधय पच्यन्तां, योगक्षेमो नः कल्पताम्। एतादृशम् अवकाशं कल्पितवद्भ्यः आचार्येभ्यः, मम व्याख्यानं श्रुतवद्भ्यः छात्रेभ्यः संस्कृताभिमानिभ्यश्च अहं कात्तज्ञं निवेदयामि। वस्तुतः केन्द्रीयसंस्कृतविश्वविद्यालयः, तत्रत्याः आचार्याः, अनन्तरं संस्कृतछात्राश्च अस्माकं सर्वेषामपि प्रेरणाभूताः। एतादृश प्रतिष्ठात्मके केन्द्रीयविश्वविद्यालयस्य परिसरे एषा संगोष्ठी जायते। तस्यां संगोष्ठ्याम् अहं व्याख्यातृरूपेण उपस्थाय यथामति वैदिकसूक्तिभिः स्वव्याख्यानं प्रस्तुतवती। एतद् मम पूर्वपुण्यफलम् इति भावयामि। एतम् अवकाशं दत्तवद्भ्यः भवद्भ्यः सर्वेभ्यः अपि पुनरेकवारं कात्तज्ञं निवेद्य विरमामि। नमस्कारः। धन्यवादाः आर्ये। भवती अत्यंत सुष्ठुतैव राष्ट्रशब्दस्य राष्ट्रीयतायाः वैदिकसंस्कृतेः च स्वरूपम् अस्माकं पुरतः उपस्थापनं कृतवती। एतत् इतोपि महत् हर्षस्य विषयः अस्ति यत् भवत्याः प्रायः अधिकानि उदाहरणानि वैदिकवाङ्मयात् आसन् इत्यनेन पुनः प्रमाणम् अस्माभिः प्राप्यते यत् अस्माकं मातृशक्ति अपि वैदिकवाङ्मये कियत् अधिकारं स्थानं स्थापयति। अतः पुनः भवत्याः अशेष धन्यवादं सम्रेडं धन्यवादं वच्मि। अस्माकं पुरतः सम्प्रति समुपस्थिताः सन्ति डॉक्टर फणिकुमार महाशयाः। अहं महोदयानां संस्कृत परिषद पक्षतः सुरभारती पक्षतः च प्रणतिपुरस्सरं हार्दं स्वागतं करोमि। महोदयानां स्वागतमस्ति अत्र। अग्रे समयः अस्ति अस्याः शृङ्खलायाः आधाराणाम् अयञ्चते कालः प्रतापम् आरोपयितुम् इत्यादि रूपेण सर्वदैव अस्मच्छदृशान् संस्कृतयूनः स्वक्रियया एव उपदेशं कुर्वतां सत्रस्य अस्य मार्गदर्शकवर्याणाम् आचार्याणां प्रोफेसर रमेश गुरुवर्याणां मार्गदर्शनस्य। अतः अहं साक्षात् आचार्यान् प्रार्थये यत् ते अत्र आगत्य स्वीय अलङ्कृत वाणीभिः अस्मान् अलङ्कुर्वन्तु इति। आचार्याः प्रोफेसर YS रमेश गुरुवर्याः, स्वागतम्।
सर्वेषाम् अत्र ये उपस्थिताः शुभकामनाः। भारतं जयतात्। अस्मत् प्रार्थनाम् अङ्गीकृत्य अस्याः संगोष्ठ्याः अध्यक्षं निर्वहन्तः सन्ति परमश्रद्धेयाः आचार्याः अर्कनाथ चौधरी वर्याः। अस्माकं प्रार्थनाम् अङ्गीकृत्य क्षणे एव सर्वमपि निर्माय अत्र उपस्थितवती भगिनी के वरलक्ष्मी महोदया। सम्यक् सा वैदिक संस्कृतेः अत्र उपस्थापनं कृतवती। वैदिक संस्कृत्याः संरक्षणार्थं यूनः भवतः सर्वान् अपि प्रेरितवती। भवतां सर्वेषामपि प्रेरणास्पदा सा फेसबुक माध्यमेन अस्ति इति भवन्तः अपि उक्तवन्तः। सापि तत् स्मारितवती। भवद्वारा तस्याः प्रतिष्ठा अस्ति इति सापि अङ्गीकरोति। तस्याः प्रतिष्ठया भवन्तः अपि प्रेरिता भवन्ति इति भवन्तः प्रमाणभूताः सन्ति। वस्तुतः अस्माकं यूनां देशः अयं भारतदेशः। 2020-2000 आरभ्य इतः परं यानि वर्षाणि भवन्ति, यद् दशकं भवति, यत् शताब्दं भवति, तत्सर्वं यूनामेव अस्ति। अतः युवानः अत्र अग्रे आगच्छेयुः। तेषां यूनां ज्ञानशक्तिः या देश संस्कृति संरक्षण परा भवति, सा ज्ञानशक्तिः वर्धेत। तस्यां शृङ्खलायां भवतः सर्वान् अपि प्रेरितवती सा। तस्यै अहं भवतां सर्वेषां पक्षतः हार्दं कार्तज्ञं निवेदयामि। द्वितीयम्, अस्माकम् आचार्याः अनुभवपराः, अत्यन्तं बहूनि वर्षाणि अत्र यूनां प्रेरकाः सन्ति आचार्य अर्कनाथ चौधरी वर्याः। तेषाम् अध्यक्ष भाषणं श्रोतुं सर्वेपि युवानः अहमहमिकया अत्र उपस्थिताः भवन्ति सर्वदा। तेषां वयः यद्यपि अधिकम् अस्ति, तथापि ते कर्मणा युवानः भवन्ति। तादृशाः युवानः एव यूनां प्रेरकाः भवितुं शक्नुवन्ति। अतः अहं राष्ट्रीय संस्कृत युव संगोष्ठ्याम् अध्यक्षान् इदं प्रथमतया ज्ञानवृद्धान् अत्र स्थापितवान् अस्मि। तेपि मत् प्रार्थनाम् अङ्गीकृत्य अत्र उपस्थिताः। तेषां मुखात् अपि वयम् इदानीं गणतन्त्र दिवसम् उपलक्ष्य पूर्वसन्ध्यायां संस्कृत भारतीयाः संस्कृत युवानः इति शीर्षकम् अवलम्ब्य तत् शीर्षक संदर्भे ते अस्मान् सर्वान् प्रेरयिष्यन्ति। अहम् एतद् एकं वाक्यं स्मरामि। भगिन्याः वरलक्ष्म्याः भाषणेन मया एतद् स्मृतौ आगतम्। अस्य देशस्य गौरवम्, अस्य देशस्य प्रतिष्ठा महती अस्ति। वयं वक्तुं शक्नुमः भारतस्य गौरवं कियान् अस्ति, कियत् गौरवम् अस्ति। यतः अलेक्साण्डर् यदा अस्माकं भारतं प्रति विजययात्रां कर्तुम् आगतवान्, तदानीं विश्वयात्रां कर्तुं गच्छन् स्वगुरुम् अरिस्टाटिल् महोदयं सूचयति, अहं विश्व जगत् विजययात्रार्थं प्रस्थितः, भारतदेशं प्राप्स्यामि। सः अवदत्, भारतं मा गच्छतु, भारतदेशः तादृशः महान् देशः अस्ति, भवान् तत्र पराजितः भविष्यति, अतः तत्र मा गच्छतु। परन्तु तत्र तस्य गुरोः वचनम् अस्वीकृत्य सः भारतम् आगच्छत्। पोरस् द्वारा युद्धं कृतवान्, पुनः विजयम् अप्राप्य पुनः परावृतः। तद् वयम् इतिहासमुखेन जानीमः। परन्तु सः अरिस्टाटिल् महोदय वदति, भवान् भारतं गच्छति चेत् 5 वस्तूनि मम कृते आनयतु। तत् प्रथमम् अस्ति भारतभूमेः मृत्तिका। तां मृत्तिकाम् आनयतु, अहं सर्वदा तां पूजयिष्यामि, अतः तस्मात् देशात् मृत्तिकाम् आनयतु। द्वितीयमस्ति गङ्गाजलं, तत् पवित्रमस्ति, तत् गङ्गाजलम् आनयतु। तृतीयमस्ति भागवतं, पुनः चतुर्थं भगवद्गीता, पञ्चममस्ति कश्चित् उत्तमः गुरुः। इत्युक्ते भारतदेशः तादृशः विश्वविख्यातः जगद्गुरुः आसीदिति अनेन एभिः वाक्यैरपि अस्माभिः ज्ञातुं शक्यते।
एतद् अरिस्टाटिल् स्वशिष्यं प्रेरितवान् आनेतुम्। अतः तादृश इतिहासमुखेनापि वयं भारतस्य गौरवं ज्ञातुं शक्नुमः। इदानीम् अहम् आचार्याणाम् अर्कनाथवर्याणां मुखात् भवतां सर्वेषामपि अभिप्रेरणाय अहमपि उत्सुकः स्थितोऽस्मि। अतः अत्रैव अहं किञ्चिदिव उक्त्वा भवतः सर्वान् अपि अभिनन्द्य मुख्यातिथिरूपेण उपस्थितां भगिनीं वरलक्ष्मीमपि अभिवन्द्य अहम् आचार्य अर्कनाथ चौधरी महोदयान् सविनयं प्रार्थये। सञ्चालकमुखेन सञ्चालकः प्रार्थयता। धन्यवादः। धन्यवादाः गुरुवरः। धन्याः वयं भवताम् उद्बोधनेन। भवन्तः वस्तुतः भवन्तः एव शृङ्खलायाः अस्याः कर्णधाराः सन्ति, किन्तु संक्षिप्ततया एव सर्वदा एव अत्र भाषणं कृत्वा अस्माकं कृते एव अवसरं ददति इति भवतां महानता अस्ति। आर्यै निवेद्यते वरलक्ष्मी महोदय, भवती कृपया कृष्णकान्त पञ्चार्य महोदयं होस्ट करोतु कृपया। भवती इदानीं होस्ट अस्ति। हाँ, अधुना समयः अस्ति अस्माकम् अध्यक्षवर्याणाम् उद्बोधनस्य। अधुना वयं येषाम् अध्यक्षतायाम् अत्र अस्मिन् सत्रे सङ्घीभूय अत्र संस्कृतस्य रसास्वादनं कुर्मः, तादृशः अस्माकम् आचार्यवरः प्रोफेसर् अर्कनाथ चौधरी गुरुवर्याः अस्माकं पुरतः समुपस्थिताः सन्ति, येषां ख्यातिः संस्कृतजगति द्वितीय अर्करूपेण इव सर्वदा वर्तते, येषां व्याख्याग्रन्थान् पठित्वा असौ जनः अपि काञ्चन षष्ठी प्रथमां ज्ञातवान्, तादृशाः अस्माकं गुरुवर्याः प्रोफेसर् अर्कनाथ चौधरी आचार्याः। अहं साक्षात् गुरुवर्यान् प्रार्थये यत्ते स्वीय अध्यक्षीय उद्बोधनेन अस्मान् पवित्रीकुर्वन्तु इति। आचार्याः श्रद्धेयाः प्रोफेसर् अर्कनाथ चौधरी महोदयाः। नमो नमः। श्रूयन्ते शब्दाः? आम् आचार्याः। द्वासप्ततितम गणतंत्र दिवसस्य पूर्व संध्यायां सर्वेषामपि संस्कृताभिमानिनां संस्कृत भारतीय संस्कृत यूनाञ्च हार्दम् अभिनन्दनं करोमि। भवन्तः अधुनैव प्रारम्भे राधाकान्त महोदयेन अनन्तरञ्च वरविदुष्या के वरलक्ष्मी महोदयया विस्तृतं व्याख्यानं श्रुतवन्तः। यद्यपि अल्पकालावधिकं तद्व्याख्यानं, किन्तु तत्र बहु सागर में गागर इति यथा हिन्द्याम् उच्यते तद्वदेव बहवः विषयाः तत्र ओतप्रोताः आसन्, भवन्तः श्रुतवन्तः। किञ्च संस्कृताभिमानिनः निरन्तरं संस्कृताय जीवनम् अर्पितवन्तः। अस्माकं प्रेयांसः आचार्याः YS रमेश महोदयाः ये च निरन्तरं संस्कृतं सेवन्ते स्वयमेव नहि अपितु सेवनाय यूनः निरन्तरं प्रेरयन्ति इति तेषामपि मतम् अस्माभिः अत्र श्रुतं। वस्तुतः गणतंत्र दिवस समारोहः यः वर्तते स च राष्ट्रियः समारोहः वर्तते। अंतरिक्ष अग्रवालेन अत्र राष्ट्रगीतं प्रस्तुतम्। राष्ट्र शब्दः आयाति निरन्तरम्। अयि भोः युवानः, भवन्तः जानन्तु पूर्वं केचन व्याक्षिपन् अस्मासु यत् राष्ट्रस्य अवधारणा नास्ति संस्कृत वाङ्मये
किन्तु ते मूढाः न जानन्ति अस्माकं देशस्य यद् राष्ट्रगानं वर्तते जनगणमन इति, यत्र च पञ्चाम्बुप्रदेशतः आरभ्य कन्याकुमारीं यावत् भारतस्य एकतायाः प्रतिपादनं दृश्यते, सा च अवधारणा तैरपि रवीन्द्रनाथ महोदयैः कुतश्चित् गृहीता। सा च अवधारणा कुतः गृहीता इति भवन्तः जानन्ति? न जानन्ति चेत् वदामि। अयं च अभिप्रायः वस्तुतः वाल्मीकेः प्रेरणयैव तेन गुरुणा रवीन्द्रनाथेन प्राप्ता वर्तते। पश्यतु, आदिकविः वाल्मीकिः स्वयमेव वदति रामायणे, तत्र द्रविडाः सिन्धुसौवीराः सौराष्ट्रा दक्षिणापथः पथाः बंगांग मगधा मत्स्याः समृद्धाः काशीकोशलाः। किंच अस्माकं राष्ट्रगाने विन्ध्य हिमाचल इत्युक्त्या पर्वतीय क्षेत्राणां पर्वतानां च गंगा यमुना इत्यादीनां नदीनां च वर्णनेन अखण्डस्य भारत राष्ट्रस्य एकता प्रतिपादिता वर्तते। भवन्तः पठन्त्येव श्लोकं महेन्द्रो मलयः सह्यः सुक्तिमान् ऋक्षपर्वतः विन्ध्यश्च पारियात्रश्च सप्तैते कुलपर्वताः। किंच अतीव प्रसिद्धं पद्यम् अस्माभिः प्रतिदिनं स्नानकाले स्मर्यते, तद्विषये कथनस्य आवश्यकता नास्ति, गंगे यमुने चैव इत्यादि इत्यस्य। वस्तुतः अस्माकं कालिदासोऽपि यदा लिखति अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौ तोयनिधिव गाह्य स्थितः पृथिव्या इव मानदण्डः। एतच्च भारतं यद् राष्ट्रं वर्तते तद् राष्ट्रं पृथिव्याः मानदण्डेव अस्माकं राष्ट्रं वर्तते। तत्र पूर्वमपि चर्चा कृता वर्तते। तत्रापि कालिदासः समुद्रयोः चर्चां करोति, किंच हिमालयस्य चर्चां करोति। अद्य गणतंत्र दिवसे अस्माभिः तत् चिन्तनीयं वर्तते। वयम् अस्य राष्ट्रस्य युवानः, वयम् अस्य राष्ट्रस्य नागरिकाः, अस्माकं कृते संविधानेन काश्चन किमपि स्वातन्त्र्यं, काश्चन स्वतन्त्रताश्च प्रदत्ताः सन्ति, यासां च चर्चा अधुनैव वरलक्ष्मी भागया कृता वर्तते। किन्तु किमपि राष्ट्रं तदैव राष्ट्रं भवति यदा तत्रत्याः नागरिकाः, तत्रत्याः पर्वताः, तत्रत्याः नद्याः, तत्रत्यानि काननानि, तत्र स्थिताः समुद्राः सुरक्षिताः भवन्ति। एतेषां सुरक्षायाः कारकः अस्माकः भवति, राजा भवति। गणतंत्र काले अस्माकं जननायकाः भवन्ति। किन्तु अयि भोः युवानः, भवन्तः जानन्ति अस्माकं राष्ट्रस्य अधुना कीदृशी स्थितिः वर्तते। एकतः यः हिमालयः अस्माकं रक्षको वर्तते, यस्य हिमालयः देवतात्मा वर्तते, तस्य हिमालयस्य महान् भागः वर्तते, स च केनचित् अपहारितो वर्तते। तत्र निरन्तरम् उपद्रवः प्रचलति। तस्य उपद्रवस्य शमनाय अस्माकं राष्ट्रं निरन्तरं चिन्तयति। तथा अथ भवन्तः जानन्ति प्रतिवेशिनः अस्माकं कीदृशाः सन्ति। तत्र किं कर्तव्यम् अस्ति अस्माकं यूनां? राष्ट्रे ये वयं वसामः, राष्ट्रे ये वयं अत्र स्थित्वा राष्ट्ररक्षणाय प्रतिबद्धाः स्मः, तेषां कर्तव्यं किमस्ति? राष्ट्रे ऐक्य संपादनम्, सांस्कृतिकम् ऐक्यम् अस्ति। वस्तुतः या भारत भूमेः अधुना वन्दना कृता, तत्र
इयं भारत भूमिः स्वस्य श्यामला वर्तते तत्र एकतः पश्यामः वयं स्वातन्त्र्यस्य उच्छृङ्खलतापूर्वकं प्रयोगं कुर्मः या धरित्री श्यामला तस्यैव पुत्राः अधुना कारणवशात् न तत्र किमपि कारणविशेषं पश्यामः श्वः गणतन्त्र दिवस समारोहः तत्रैव केचन अधुना अन्यत् कार्यक्रमं सम्पादयितुम् ईहन्ते ते च राष्ट्रस्य दौर्बल्यम् उत्पादयितुं चिन्तयन्ति तद्विषये भवद्भिः सर्वैः जागरूकेण भाव्यं यतो हि तादृशी स्थितिः राष्ट्राय श्रेयस्करी नास्ति इति। किञ्च वयं सर्वदैव चिन्तयामः अस्माकं यद् राष्ट्रं वर्तते तद् राष्ट्रम् अस्ति कीदृशम् जनतन्त्रात्मकं तत्र यः शासकः यश्च राजा अधुना राजा नास्ति किन्तु शासकः तस्य किं कर्तव्यमस्ति दुष्टस्य दण्डः सुजनस्य रक्षा न्यायेन कोशस्य च संप्रवृद्धिः अपक्षपातोऽर्थिषु राष्ट्ररक्षा पञ्चैव यज्ञाः कथिताः नृपाणाम् अस्माकं ये नृपाः अधुना देशे सन्ति ते ऐकमत्या किमपि न वदन्ति मुंडे मुंडे मतिर्भिन्ना यत्र तत्र प्रान्ते ये नेतारः भवन्ति ये शासकाः सन्ति तत्रापि ऐकमत्यं नास्ति तत्र ऐकमत्यं स्थापयितुम् अस्माकं यूनां कर्तव्यम् अधुना वर्तते महान् महत् तद्दृष्ट्या भवद्भिः अधुना चिन्तनीयं वर्तते यतो हि अस्माकं तु वर्तते प्रसिद्धा उक्तिः वसुधैव कुटुम्बकम् इति यदा वयं पृथ्वीमेव कुटुम्बकं मन्यामहे तदा राष्ट्रं तु अस्माकम् अस्ति एव अतएव भूमिसूक्ते अन्ताराष्ट्रिया भावना स्पष्टं दिग्गोचरी भवति यथा माता भूमिः पुत्रोऽहं पृथिव्याः माता पृथिवी मही इयं किंच पृथ्वी धारकञ्च तत्त्वम् अधुनैव भवत्या उक्तं सत्यं बृहदुग्रं दीक्षा तपो ब्रह्म यज्ञः पृथ्वीं धारयन्ति अथर्ववेदस्य अयं मंत्रो वर्तते किंच समाजाय अपि बहुविधाः विचाराः संस्कृत वाङ्मये सन्ति इति भवन्तः पठन्ति अधुनैव वैदिक राष्ट्र गानम् अस्माकं विदुष्या अत्र श्रावितं वर्तते तथापि भवन्तः चिन्तयन्तु अत्र कीदृशं चिन्तनम् अस्माकं वर्तते वेदे वस्तुतः मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षा में अत्र एकवचनस्यापि अहम् इत्यस्य प्रयोगः बहुवचनस्य वयम् इत्यस्यापि प्रयोगः अतः अस्माकं ये राजानः सन्ति ते अहं भावेनापि राष्ट्रचिन्तनं कुर्वन्तु किंच वयं भावेनापि राष्ट्रचिन्तनं कुर्वन्तु तत्र याः काश्चन समस्याः भवन्ति तस्य कृते सर्वकारः चितो भवति सः सर्वकारः कार्यं करोति सर्वकारः निरन्तरं समीचीनं कार्यं कुर्यात् तदर्थम् अस्माभिः सर्वदैव प्रयत्नितव्यम् किंच अस्माकं राष्ट्रे भ्रष्टाचार विषये पूर्वं बहु श्रुतम् अधुनापि श्रूयते एव तथापि तत्र अस्माकं किं कर्तव्यं वयमेव तत्र प्रतिनिधिभूताः भवामः अस्मास्वेव कश्चन अधिकारी कश्चन नागरिकः कश्चन अन्यः किं करोति सः वस्तुतः अन्यदीयं धनं स्वकीयं कर्तुं वाञ्छति राष्ट्रियं च धनं स्वकीयं कर्तुं वाञ्छति अयि भोः युवानः भवद्भिः चिन्तनीयम् ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः मा गृधः कश्चित् धनम् इति अस्माकं शास्त्रं वदति किंच आत्मभावनायाः निदर्शनं पंडिताः समदर्शिनः इति वयमेव वदामः किंच यस्तु सर्वाणि भूतानि आत्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते इति यदा वयं चिन्तयामः तदा
वयं पश्यामः समाजस्य कृते अपि सौमनस्यम् अस्माकं शास्त्रेषु प्रतिपादितं वर्तते। परिवारस्य सौमनस्य विषये अपि अस्माकं शास्त्रेषु प्रतिपादितं वर्तते। किंच एकः प्रतिनिधिर्भूतः अस्माकं धन्वन्तरिः ब्रूते किम् अस्माभिः कर्तव्यम्। तत्र व्यासः पूर्वं किम् उक्तवान् आसीत्, परोपकारः पुण्याय पापाय परपीडनम्। अयि भोः युवानः, स्मरन्तु धन्वन्तरिं। सः वदति, न त्वहं कामये राज्यं न भोगान् न सुखानि च, कामये दुःखतप्तानां प्राणिनाम् आर्तिनाशनम्। अतः अस्माभिः सर्वैः किं कर्तव्यम्, प्राणिनाम् आर्तिनाशाय एव प्रयासो विधेयः। यूनां तत् महत् कर्तव्यं वर्तते, यतो हि अस्माकं राष्ट्रं वर्तते यूनां राष्ट्रम्। भवन्तः सन्ति बहुसंख्याकाः। अतः पुनश्च अस्माकं यद् राष्ट्रं वर्तते तस्मिन् राष्ट्रे पूर्वकाले एव वैदिक ऋषिः मधुमयम् अस्माकं राष्ट्रं भवतु इति अकल्पयत्। अतएव ऋग्वेदे उक्तं, मधुवातारितायते मधुक्षरन्ति सिन्धवः, माध्वीर्नः सन्तोषधीः मधुनक्तमुतोषसो मधुमत् पार्थिवं रजः। मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमान्नो अस्तु सूर्यः, माध्वीर्गावो भवन्तु नः इति। वयं सर्वत्र मधुमयं वातावरणं वाञ्छामः। तदर्थम् अयि भोः युवानः, भवन्तः अधुना जागरूकाः भवन्तु। भवताञ्च यत्किमपि प्राचीनतमं वर्तते धनं, विद्यारूपं धनं, तस्य संरक्षणाय निरन्तरं भवन्तः चेष्टन्ताम्। तदैव अस्माकं राष्ट्रं सुरक्षितं स्थास्यति। राष्ट्रे च योऽयं महान् उत्सवः गणतन्त्र दिवसात्मकः श्वः आयोक्ष्यते, तस्यापि साफल्यं शताधिक वर्षाणि यावत् अवश्यं स्यात् इति विभावये इत्येव उक्त्वा अहं भवतः सर्वान् अपि यूनः आशीर्वचोभिः सभाजयामि। जयतु भारतं, जयतु संस्कृतम्। धन्यवादाः आचार्याः। वस्तुतः भवताम् उपदेशवाग्भिः अस्माकं मम मनसि एतावत् रूपकम् उपस्थितं यत् यस्मिन् समये कादम्बर्यां चन्द्रापीडस्य पुरतः शुकनासः आगत्य चन्द्रापीडाय यत् उपदेशवाचं वदति तस्य स्वरूपं कीदृशं भवेत्, अहमद्य तस्य किञ्चित् प्रकारम् अविज्ञातवान्। भवताम् उपदेशेन वयं सर्वेपि पवित्रीकृताः। अग्रे तदर्थं भवताम् अशेष सम्रेडं धन्यवादं वच्मि अहम्। ईशेच्छया समयानुसारेण सत्रमिदं स्वपूर्णतां याति। अग्रे अतः अन्तिम कार्यक्रमेऽस्मिन् समागतानां समेपि अतिथीनां धन्यवादं ज्ञापयितुम् आकारयामि मित्रपरवरं दीपक चौधरी महोदयं, यः अत्र आगत्य अस्माकम् अतिथीनां श्रोतृवृन्दानां च धन्यवाद ज्ञापनं कुर्यात् इति। आयुष्मान दीपक चौधरी महोदयः। धन्यवादं ज्ञापयितुम् आहूतः अस्मि, अतः सर्वे आचरामः। दीपक जी कृपया माइक सम्यक् करोतु स्वस्य। श्रूयते वा? आम्, उत्तमम्। नमोस्तु सुरभारत्यै। भवन्तः जानन्ति एव अद्य इदानीं येषां व्याख्यानं वयं श्रुतवन्तः ते परमविदुषः, शाब्दिकप्रवराः, न्यायादिदर्शनेषु अव्याहतगतयः सन्ति। तेषां व्याख्यानं श्रुत्वा
नितरां धन्याः वयम्। अतः तेभ्यः शाब्दिक प्रवरेभ्यः न्यायादि दर्शनेषु अव्याहत गतिभ्यः मिथिलाललामभूतेभ्यः विविध ग्रंथि भेदन दक्षेभ्यः विविध विद्योतितान्तःकरणेभ्यः विविधानां परिसराणां प्राचार्य पदम् अलङ्कुर्वद्भ्यः कुलपतिपदचरेभ्यः ज्ञानवृद्धेभ्यः वयोवृद्धेभ्यः यशोवृद्धेभ्यः अथ च कर्मणा युवाभ्यः प्रशासन विशारदेभ्यः गुरुभ्यः प्रणति पुरस्सरं धन्यवादं विज्ञापयामि। ततश्च अस्य कार्यक्रमस्य मुख्य अतिथिरूपेण समागतानां मातृकल्पानां संस्कृतयूनां प्रेरणापुञ्जानां भाग्यनगरस्थित उस्मानिया विश्वविद्यालयस्य संस्कृत अकादम्याः उपनिदेशिका पदम् अलङ्कुर्वतीनां विदुषीणां विविध भाषा विज्ञानां प्रथितयशस्कानां संस्कृत हित साधिकानां चरण नलिनयोः प्रणति पुरस्सरं धन्यवादं वितनोमि। ततश्च अहर्निशं सुर से भारती सेवाम् आचरन्ति ये तेभ्यः छात्रवत्सलेभ्यः अस्माकं प्रेरणापुञ्जेभ्यः संस्कृत हित साधकेभ्यः संस्कृताभिमानिभ्यः अस्मद् गुरुभ्यः नतिपुरस्सरं धन्यता वाकं प्रशास्महे। ततश्च अस्मिन् कार्यक्रमे ये प्रविधि द्वारा साहाय्यं कुर्वन्ति तेषां समेषां प्रविधि सहायकानां कृते धन्यवादाः। ततश्च ये प्रतिभागिनः इदानीम् अत्र समुपस्थिताः समवेताः सन्ति तेषां समेषां कृते धन्यवादं विज्ञापयामि। ततश्च अन्ते ये इदानीं फेसबुक आमुखपटल द्वारा पश्यन्ति ततः अनन्तरं च रक्षन्ति तेभ्यः समेभ्यः धन्यवादं विज्ञापयामि। कुशल संचालकेभ्यः मित्रमणिभ्यः राधाकान्त वर्येभ्यः धन्यवादं विज्ञाप्य विरमामि। धन्यवादः सम्रेडं भवतां दीपकवर्यः। अन्ते शान्तिमन्त्रम् उच्चारयितुम् आह्वयामि मित्रप्रवरान् अंकित शर्मा वर्यान् यः सः अत्र आगत्य शान्तिमन्त्रं वदेदिति। मित्र अंकित शर्मा। धन्यवादः। स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः लोकाः सन्तु निर्भयाः। ओम शांति शांति शांति। धन्यवादः। धन्यः। अत्र समागतानां समेषामपि गुरुचरणानाम् आज्ञां हृदि निधाय
सत्रस्यास्य औपचारिक रूपेण समापनं समुद्घोषयामि अहम्। सत्र समापनम्। श्वः अस्माकम् अस्याः संगोष्ठ्याः द्वितीयसत्रं वर्तते। तस्य समयः अस्ति प्रातः 11:15 अतः भवन्तः सर्वेपि स्वसमयेन आगत्य अस्माकम् उत्साहवर्धनं कुर्वन्तु इति वारं वारं प्रार्थना वर्तते। अस्माकम् आचार्याणां कृते अपि वारं वारं प्रार्थना इयं वर्तते यत् ते अपि श्वः 11:00 आगत्य अस्माकम् उत्साहवर्धनं कुर्वन्तु इति। अग्रे कृष्णकान्तः किमपि यदि सूचना अस्ति चेत् भवतां समीपे अस्ति मञ्चः। स्वागतं। तदेव भवता उक्तमेव, श्वः कार्यक्रमस्य द्वितीयसत्रं वर्तते। तत्र प्रायः 23 भाषासु प्रस्तुतयः भविष्यन्ति। तत्र भवन्तः सर्वेपि समागत्य नः उपकुर्वन्तु। धन्यवादाः। सभा समाप्ता। अर्कनाथ चौधरी महोदयानां दर्शनभाग्यं